या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती विशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आद्या जगद्व्यापिनीम् वीणापुस्तकधारिणीम् अभयदाम् जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थिताम् वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् येनाक्षरसमाम्नाय महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् सर्वेषाम् आगतानां स्वागतं करोमि। सम्प्रति अचसन्धौ वयं यणसन्धि तथा यान्तावान्तादेशसन्धि विषये अधीतवन्तः। एतस्मिन् कापि शङ्का अस्ति वा? अन्यथा वयम् अग्रे सन्धौ पश्यामः। महोदय, यणादेश विषये अथवा अयायादेश अथवा अवावादेश विषये कापि शङ्का अथवा सन्देहः वर्तते चेत् पृच्छतु। तस्मादनन्तरं अग्रे वयं नूतनस्य विषयस्य अध्ययनं कुर्मः। अस्तु, तर्हि अहमेव प्रश्नं करोमि। सुचित्रा भगिनी, शंभो सुचित्रा, शंभो अधिकम् ए एतस्मिन् का सन्धिः भवति? कः सन्धिः भवति? अन्य कोऽपि मा वदतु। अवादेशः अस्ति महोदय। शंभो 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 भो इत्यत्र ओकारस्य स्थाने अवादेशः भवति। अवादेशः सन्ति यान्तावान्त। उत्तमं। रूपं कथं भवति? शंभवे। उत्तमम्। इदानीं मैथिली भगिनी, पृच्छामि वा? शक्नोमि महोदय। अस्तु। नायक इत्यस्मिन् कः सन्धिः अस्ति? सन्धिविग्रहं करोतु कृपया। नायकः। नायकः न तत्र एचो ये तदपि एचो यव सन्धि। तत्र रूपं कथं भवति? ने अकः सन्धि विच्छेदं करोतु कृपया। ने अधिकम् अकः एकार अन्य कोऽपि नै अधिकम् अकः नै स्थाने आय न अधिकम् आय नायकः। नै अधिकम् अकः नायकः। धातुद्वयमस्ति, तस्मादनन्तरं वयं व्यञ्जने अस्ति, हलादि अस्ति प्रत्ययः। वयं तत्रापि वयं अयादिसन्धि कर्तुं शक्नुमः। धातु कौ, there are two dhatus for which we can do the ayadi sandhi, even though the sandhi is happening between a vowel
and in consonant. लोप माता- यकार लोप वकार उपयोग ची धातु and पुनः जी धातु, पुनः एक बार शी धातु and जी धातु, प्रत्ययः शय्यम कः? जय्यम, यत् प्रत्याहार उत्तमम्। परे, प्रत्याहार न, प्रत्ययः। यत् प्रत्यय परे, उत्तमम्। क्षी क्षये जी जये शक्यतार्थे, शक्यार्थे। उत्तमम् उत्तमम्। तादृशमेव अवावादेशः यदा भवति ते कथं भवति? यकारादिप्रत्यये कथम् आगच्छति? अहं वदामि वा? वदतु। गो और यम, गौव्यम। नहीं, किसमें होता है वो आप बताइए पहले, उदाहरण बाद में। इसमें होता है यानी वकार ओकार और ओकार और ओकार को यकार आदि प्रत्यय देख के नहीं बोलने का यकार आदि सुजाता जी। प्रत्यय लगता है ना। कौन सा? यकार आदि प्रत्यय। हाँ हाँ, तो ओ को यकार आदि प्रत्यय लगाता अव होगा और औ को आव होगा। तो गो यम है तो गौव्यम होगा, और नौ यम है तो नव्यम, नाव्यम आव होता है, नौ होता है। कैसे आय हुआ? आव का आव हुआ ना, आव हुआ। हाँ आव हुआ, और गो का ओ का गौ अव हो गया। आव हुआ, ठीक। हाँ हाँ समझ में आया सबको? हाँ। सर्वे अवगन्तुं शक्नुवन्ति खलु? प्रश्नः उत्तराणि च। There are two exceptions. एकवारं भवान् एव वद, कृपया। न एकवारं न, मया बहुवारम् उक्तमासीत्, परन्तु अयादिसन्धिमध्ये एकस्मिन्नेव यदा उदाहरणमस्ति चेत् क्षि क्षये जी जये, यदा तस्मादनन्तरं यदा यत् प्रत्ययः भवति, यत् प्रत्ययः यकारादि प्रत्ययः, यकार आदि यस्य सः केवलं यत् प्रत्ययः एव, अन्य कोऽपि प्रत्ययः न। धातु द्वयमेव भवति, क्षि क्षये जी जये। अनेन तस्यापि अयायादेशः भवति। Although the ayayad sandhi happens only in the swaras, yanta vanta desha, only swaras, two swaras. But here, that ekara is followed by a yat pratyaya, which is starting with a vyanjana. And still then we are getting the ayayadi sandhi. Similarly, for the avavadesha sandhi, any dhatu or a shabda ending with an okara or a aukara followed by any yakaradi pratyay. There is no restriction in the yakaradi pratyay. Yat kopi yat yakaradi pratyaya bhavet. पूर्वस्मिन् किम् आसीत्? केवलं यत् प्रत्ययः एव, शक्यार्थे एव। परन्तु अत्र यत् कोऽपि प्रत्ययः भवेत्, ओकार अस्ति औकार अस्ति, तस्मादनन्तरं यदा यकारादि प्रत्ययः अस्ति चेत् तत्रापि अव आव आदेशः भवेयुः। अवगच्छन्ति वा? मनसि अस्ति वा नास्ति? आम् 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 महोदय, विस्मृतम्? इदानीं दृश्यते वा? दृश्यते महोदय। पूर्ववर्णसूत्रं किम् अस्ति? वान्तो इ प्रत्यये। वान्तो इत्युक्ते अत्र वान्तः, व अन्तः, अव वा आव वा व वान्त प्रत्यय खलु, वान्त शब्दः एंडिंग विथ अ वकार। वान्तो इ प्रत्यये,
ये इति सप्तमी, यकारस्य सप्तमी विभक्ति यी। यदा कोऽपि वान्तशब्दः तस्मादनन्तरं यदा यकारादिप्रत्ययः आगच्छति तत्रापि अवादेशः भवति। पश्यतु, गो अधिकं यम गव्यम, नौ अधिकं यम नाव्यम, लो अधिकं यम लव्यम। अस्तु, एतस्मिन् शङ्का अस्ति वा? न महोदय। तर्हि एतावत् पर्यन्तं यत् सन्धिम् अस्माभिः अधीतं तस्मिन् किम् अभवत्? पूर्ववर्णस्य आदेशः भवत्। पूर्वस्य वर्णस्य स्थाने कोऽपि आदेशः अभवत्। यथा इको यणचि इत्यस्मिन् एकस्थाने यणादेशः अभवत्, परन्तु इको वर्णः कुत्र अभवत्? पूर्वस्मिन् वर्णे, पूर्वस्मिन् स्थाने एव आसीत्। इदानीम् एचो यवायावः एतस्मिन्नपि एच् वर्णः पूर्वमेव आसीत्, तस्मिन् स्थाने एव परिवर्तनम् अभवत्। इदानीं ये सन्धयः वयम् अध्येतुं गच्छामः तस्मिन् पूर्वपरयोः स्थाने एकः आदेशः भवति। पूर्वपरयोः स्थाने एकः आदेशः भवति। कदाचित् नूतनः वर्णः भवेत्, कदाचित् पूर्ववर्णः भवेत्, कदाचित् परवर्णः भवेत्, परन्तु अनयोः स्थाने एकः एव आदेशः। यथा वयं पश्यामः, रमा अधिकम् ईशः, अत्र आकार अस्ति, ईकार अपि अस्ति। अनयोः स्थाने एकार विधीयते, रमेशः। तो आकार अपि गच्छति, ईकार अपि गच्छति। नूतनवर्ण एकार तयोः स्थाने आगमिष्यति खलु। अयम् एकादेशः इति कथ्यते। पूर्वपरयोः स्थाने, पूर्ववर्ण परवर्णयोः स्थाने एकः आदेशः भवति। वयं सूत्रं पश्यामः। एक पूर्वपरयोः इति सूत्रं 6184। एक पूर्वपरयोः, पूर्वपरयोः का विभक्ति अस्ति अस्मिन्? सप्तमी द्विवचनमस्ति खलु? न न न न न षष्ठी द्विवचनं। षष्ठी द्विवचनम्। अनेन तयोः स्थाने परिवर्तनं भवति। स्थानी अस्ति, षष्ठी अस्ति चेत् स्थानी अस्ति। इदानीम् एकः इति उपदेशः, इति आदेशः अस्ति। तो उभयोः स्थाने एकः इति वर्ण आदेशः खलु। अवगम्यते वा? Now then we will go to another. This is the adhikar sutra. This will continue with all the other sandhis like guna sandhi, vruddhi sandhi, savarna dirgha sandhi, purva rupa sandhi, para rupa sandhi. But this is the adhikar sutram that will go for all the sandhis. Purva ekah purva parayoho. This is the adhikar sutra. So we don't have to repeat ekah purva parayoho every time. पूर्ववर्णस्य परवर्णस्य स्थाने एकः वर्णः आदेशः। नूतनवर्ण भवेत् अथवा पूर्ववर्ण भवेत्, परवर्ण भवेत्। अस्तु, एतस्मिन् चित्रे किं वयं पश्यामः? अच् सन्धौ अच् वर्ण तथा अच् वर्ण, अनेन अच् सन्धिः भवति। पूर्वदेश इत्युक्ते पूर्वस्मिन् स्थिते वर्णस्य स्थाने इको यणचि यणादेशः भवति, पूर्वस्य वर्णस्य स्थाने। तादृशमेव पूर्वादेशः भवति एचो यवायावः यान्तावान्तदेशसन्धौ अपि तादृशमेव भवति पूर्वस्य वर्णस्य स्थाने। इदानीम् एकादेशः चतुर्विधाः सन्ति।
वयं पश्यामः अग्रे। सूत्रम् एकः पूर्वपरयोः। संहितायाम् एकः पूर्वपरयोः। पूर्वपरयोः इति स्थाने षष्ठी। अस्तु, तयोः स्थाने एकः वर्ण एव विधीयते। तयोः स्थाने एकः एव वर्ण आगच्छति। दैट इज द अधिकार सूत्र। नाउ द संधि स्टार्ट्स बेसिकली। अस्मिन् अधिकारे विद्यमानेषु सूत्रेषु षष्ठ्यन्तं पदं सानि न विद्यते। केन कारणेन न विद्यते? करेण, दिस इज द अधिकार। पूर्वपरयोः इट इज स्थानि already is given. So this is the adhikar sutra, is anuvrti is carrying forward everywhere. Now the adesha kadachit nimittam bhavati. कदाचित् पूर्वनिमित्तं कदाचित् परनिमित्तं च दत्तमस्ति। वयं पश्यामः। Okay? So first sandhi is called पूर्व रूप संधि। पूर्व रूप संधि सूत्रमस्ति एङ्गः पदान्तादति। एङ्गः पदान्तादति 61109। 61109। किं वदति इदं सूत्रम्? एङ्गः, एङ् इति प्रत्याहार अस्ति। के वर्णः आगच्छति? ए ओ ए ए सर्वे ए ऐ ओ ए ना ना ओ आई नहीं ए ओं ए ध्वनिः। ओ ए ओ ए ओंग ओ ए ए ओ ओ ए ओ केवलम ए तथा एकार अथवा ओकार एते वर्णद्वयम् आगच्छति। पदान्तात्, it has to be at the end of the padanta. पदान्तात् एङ्गः अति। अति इत्युक्ते ह्रस्व आकार। यदा पदान्ताद् एङ्गः तस्मात् अनन्तरं यदा ह्रस्व आकार विद्यते तर्हि पूर्वपरयोः स्थाने एकः आदेशः भवति। सः कः आदेशः? पूर्वरूप आदेशः। Mahodaya, I have a doubt here. I haven't yet Yes, started explaining and you have started doubting already. no, because that whatever is there, that avagraha chinna denotes the letter akara. Can it be called as a lopa? No, it's only adesha. So it is not Parayoho compulsory. It is not compulsory to put an avagraha chinnam. It is for our own ease that we are writing that avagraha chinna to mark that there was a presence of an akara. It is not a lopa. Okay. Dhanyavada. Hrasva akare pare. Mind that if it is an akara, then this sandhi will not apply. So very specific sandhi, and this will act as a badhaka sutra of echo yavayavah sandhi, ayadi sandhi. पदान्ते एकार अस्ति तस्मात् अनन्तरम् अकार अस्ति। यदा वयम् अयादि सन्धि पश्यामः एकार अस्ति अच अस्ति, अनेन अय आदेशः भवितव्यम्, परन्तु अत्र तं बाधित्वा वयं पूर्वरूपसन्धि कुर्मः। एकार एव विधीयते। वने अधिकम् अस्मिन् वनेऽस्मिन् एव भवति। इदं सूत्रम् एचो यवायावः 6178 इत्यस्य अपवादः अस्ति। पूर्ववर्ण पदान्ते एकार। माइंड दैट पदान्ते, आई एम रिपीटिंग पदान्ते। पदान्ते एकारः, पदान्ते ओकारः, तस्मात् अनन्तरं ह्रस्व अकार भवति। तस्मिन् समये एकार आदेशः भवति अथवा ओकार आदेशः भवति। अयं यान्तावान्तादेश सन्धेः अपवादः। अवगच्छति वा? शङ्का अस्ति अत्र?
लक्ष्मी लक्ष्मी भगिनी ओन्ली लक्ष्मी आर् फॉर भगिनी ह्रस्वकार महोदय। आम् ओन्ली फॉर अस्व अति खलु तपरे अस्माभिः क्रियते अत् अत् सो पदान्ते एकारः अनन्तरं ह्रस्व आकार तो रिजल्ट विल बी एकार पदान्ते ओकार अधिकं ह्रस्व आकार आदेश विल बी ओकार उदाहरणानि पश्यामः वने अधिकम् अस्मिन् अत्र एकार अपि अस्ति तस्मात् अनन्तरं ह्रस्व अकार अस्ति अनयोः स्थाने पूर्वरूप एकारः आदेश विधीयते तर्हि एकारः गच्छति अकार अपि गच्छति तयोः स्थाने एक आदेशः भवति एकार इति पूर्ववर्णस्य यः स्थाने अस्ति स एव आदेशः भवति वनेस्मिन् इति परन्तु अवग्रह चिह्नम् आगच्छति खलु। it is not compulsory. It is not compulsory. We write for our own ease or comfort. Oh, okay. If we don't write also, no problem then. No problem. Okay. पचते अधिकम् असौ अनिवार्यता नास्ति, अनिवार्यता नास्ति। नास्ति नास्ति तर्हि तत्र किन्तु सन्धि तर्हि तत्र उच्चारणस्य अपि कापि भिन्नता न आवश्यकी किल? न वर्तते भगिनी कदापि न वर्तते अवग्रहचिह्नेन उच्चारणस्य भिन्नता न वर्तते यतोहि वयम् एकारः वयं द्विमात्रकालिक एकारः अस्ति खलु यदा पुनः एक अवग्रहचिह्नं योजयामः तर्हि त्रिमात्रकालिक भवेत् प्लुत भवति क्या तस्मिन् समये तु एवं वयं न वक्तुं शक्नुमः वनेस्मिन् एव वक्तव्यं वनेस्मिन् इति न वयं प्लुतं न कर्तुं शक्नुमः अद्य धन्यवादः। पचते अधिकम् असौ अत्र एकार अस्ति तस्मादनन्तरं ह्रस्व अकार अनयोः स्थाने पूर्वरूप आदेश एकार अत्र पश्यतु वने पचते साधो हरे अत्र सर्वत्र पदान्ते विद्यमान अस्ति अस्तु हरे अधिकम् अव हरे एव अत्र लेखनविशेषः इति मया दत्तमस्ति पूर्वरूपैकादेशे कृते बहुत्र अवग्रहचिह्नस्य साहाय्येन तस्य निर्देशः क्रियते यथा वने अधिकम् अस्मिन् वनेस्मिन् इति अत्र अवग्रहचिह्नं केवलं पूर्वरूपसन्धेः ज्ञापनार्थम् अस्ति इति स्मर्तव्यम् इदं चिह्नं केवलं स्थानी अकारः आसीत् इति सूचयति अवग्रहचिह्ने उच्चारणे कोऽपि भेदः न भवति वनेस्मिन् इत्यत्र त्रिमात्रिकः चतुर्मात्रिकः वा न भवेत् अस्तु एकारः द्विमात्रिकः एव भवति समानरीत्या कुत्रचित् वयं पश्यामः यदा वयं सवर्णदीर्घसन्धिं पश्यामः तत्रापि अकारद्वयं वयं पश्यामः कुत्रापि आकारस्य स्थाने अवग्रहचिह्नं द्वयं वयं पश्यामः अत्र बाला अधिकम् आगच्छति तर्हि बाला अत्र अवग्रहद्वयं विद्यमाना अस्ति अत्र बाला गच्छति so we can understand there are two avagrah chihnam means there was an akara there having one avagrah chihnam denotes hasva akara two avagrah chihnam denotes akara but it is not compulsory अत्रापि उच्चारण समये भेदः न ज्ञायते अस्तु एतावत् परितं शङ्का अस्ति वा प्रश्नाः सन्ति चेत् यदि पृच्छन्तु बाला धन आगच्छति यदि वहां पर अकार हो पूर्व पदे और फिर आकार हो तर्हि किम भवति सवर्ण दीर्घ ही आ जाएगा उसमें अच्छा बाला अब
बाला अगच्छत कर सकते हैं आप, बाला अगच्छत, ठीक है। आगच्छति करेंगे तो वो तो लट लकार में आ ही आपको करना पड़ेगा। बाला अगच्छत, बाला है और अगच्छत है, तो आप साथ में आप बाला अगच्छत करके डायरेक्ट साथ में सवर्ण दीर्घ संधि कर सकते हैं, या बाला करके सिंगल अवग्रह चिन्ह करके गच्छत लिख सकते हैं। समझ में आया? Yes. जी जी। Mahoday, I have seen this Avargahar Chinnam, but there is no Sandhi only. Just they put instead of Akaram, some people are putting Yeah, that's what I'm Chinnam. telling. That the existence of an akara or existence of an akara सूचयति, अन्यत् किमपि न सूचयति. But no need to have a Sandhi there. Just like that also we can write, no? No, when sandhi happens, it is now when it can happen. If I read akasha, if I write akasha, so instead of instead of writing I cannot write two avagraha chinna, right? So for that has to be a sanhita, and accordingly savarna dirgha sandhi yada bhavati tasmin samaye eva akarasya va akarasya sthane avagraha chinna bhaveyu. In Shlokam, it is coming like that, isn't it, Mahodaya? Yes, it comes, but Prakrutya only when it is a Arakayas. but In only in Saundarya case of, Lakani. yes, it comes in this type of sanhita. Tatra pashyatu That hare is given padante, tat karane padante, not adi nasti. ante. That happens only padante. यदा पद नास्ति चेत अयं संधि न भवति, then standard yanta vanta संधि भवति. हरे अधिकम अव हरेव, हरे अधिकम अव, एकार अस्ति अकार अस्ति ह्रस्व अकार, पदान्ते एंग वर्ण, अनन्तरं ह्रस्व अकार, एतयोः स्थाने पूर्ववर्ण एकारः आदिष्टः, अनेन पूर्वरूप आदेशः हरेव इति. So I have written both the forms, hareva with avagraha and hareva without avagraha. It is the same. There is no change in the pronunciation also. Astu? Avagम्यते वा? विष्णो अधिकम अव, विष्णोव, ओकार अस्ति अनन्तरम् अकार अस्ति, ओकार एव आदिष्टः, पूर्ववर्ण आदिष्टः. गृहे अधिकम अहम, गृहे हम, एकार एव आदिष्टः. मार्गे अधिकम अन्यः, मार्गिन्यः, पूर्ववर्ण आदिष्टः. को अधिकम अपि, कोपि, ओकार अस्ति तस्मादनन्तरं ह्रस्व अकार अस्ति, पूर्ववर्ण ओकार एव आदिष्टः. देवो अधिकम अतिथिः, देवोतिथिः, ओकार अस्ति अकार अस्ति ओकार आदिष्टः. अवगच्छति वा? सन्देहाः सन्ति वा मनसि? No. First we must do Purva Rupa Sandhi to eliminate that ye, wo and those things. Otherwise we will end up doing Yanta Vanta, no sir? Yanta Vanta is a general rule, but this is very specific, so you have to first see whether this is applicable or not. Yeah. If this first is we have to- applicable, then we have to apply this first. Yes. Otherwise, we go to Yanta Vanta. तर्हि वयम् अभ्यासं कुर्मः. सन्धिं कुरुत. विष्णो अधिकम् अवतारः. सोमशेखर महोदय, विष्णो अधिकम् अवतारः. विष्णोऽवतारः. विष्णोऽवतारः. अस्तु.
शंभो अधिकम अव। लक्ष्मी आर भगिनी, शंभो शं- अधिकम अव। शंभोव उत्तमम। बाले अधिकम अनुसर। सुचित्रा जे महोदय। बालेनुसरः बालेनुसर। बाले अनुसर। उत्तमम। पाठने अनुभवः। एस लक्ष्मी महोदय, पाठने अनुभवः। पाठनेनुभवः। तत्र वयं कुत्र अवग्रहचिह्नं स्थापयामः? अनन्तरं ने अनन्तरम् अवग्रहचिह्नं स्थापयामि। समर्थः वदति वा? काले अधिकम अकाले। काले अधिकम् अकाले एकार अधिकम् अकार सो एकारः अधिकम् अवग्रहचिह्नं भवति काले काले भवति। उत्तमं। काले काले। उत्तमं। धन्यवादः महोदय। संधिं विभजत। योऽन्तः। छायाजी भवती वदतु। योऽन्तः। यो प्लस अन्तः। उत्तमं। यो प्लस अन्तः। योगोऽस्ति। मैथिली भगिनी, योगोऽस्ति। योगो अधिकम् अस्ति। उत्तमं। येऽपि। सोमशेखर महोदय। हाँ महोदय, ये प्लस अपि। उत्तमम्। आस्क 5 महोदय, नाम किं भवत्याः? पद्मावती जी। आस्क 5 महोदय। महोदय अहं वा पद्मवल्ली? न आस्क 5। व्हाट इज आस्क 5? रक्तवर्णे स्यूतं धारितं स। अन्म्यूट भवतु, अन्म्यूट भवतु। Some this ask why is coming. I too don't know how it is coming. My son must have done something in between. My name only I usually come, but sometimes he logs in Okay. with some email. What is your name? Padmavati, yes. I will change it, sir. I think he has logged in for some email and I got into trouble. Because this Zoom comes with that logged in email ID that I was not knowing. I'll change it. Okay, not an issue, not an issue. Otherwise, it will be difficult for me to call you by name. Exactly. Padmavati, yes. Sir, I have one doubt. This yontaha, madam told yo plus antaha. But this jontaha formula we studied, no sir, all along. Ja plus. That there is a visargam and then we put antaha. No, here that does not work. What is that? It's the same What? thing. It is same thing. Visarga sandhau अस्माभिः किं कुर्मः? विसर्गस्य उत्वं कुर्मः। ता अकार अस्ति उकं गुण भवति, ओकार भवति। After that, this has come. Yes. I was confused. Now visarga sandhya or what is this? Okay, sir. Which one I have to tell? सप्तमोऽध्यायः। That's Saptamo Adhyayah. उत्तमम्। हृदयानुभूयते। भवानी सुब्रह्मण्यं भगिनी वदतु। हरि ओम् महोदय। हरि ओम्। हृदययोग अनुभूयते। पुनः एकवारं। हृदययोग अनुभूयते। हृदये न स्यात् तत्र, हृदये। ये भवेत् खलु। एव अस्ति। I was also wondering, akara, savarna dirgha sandhi. केनापि मया न दर्शितं खलु, केनापि मया न दर्शितं यत् भवतः टङ्कणदोषः अस्ति। अस्तु, स्वरसन्धिम् अभिज्ञाय विभजत। इदानीं there is a mixture of sandhis here. अस्तु, वदतु। कः वदति? रीटा भगिनी वदति वा? यस्त्विन्द्रियाणि मनसा नियमारभते जज्जुना। अहं वदामि सर। अस्तु, लक्ष्मी भगिनी वदतु। ट्रै करोमि। हाँ, प्रयत्नं करोमि। करोतु। यस्तु इन्द्रियाणि मनसा यन् सन्धि आगच्छति देर्। नियम्यारभते
नियम्य आरभते नियम्य सवर्णदीर्घ आरभते नियम्य आरभते अवग्रहचिह्नम् अधिकम् अर्जुन किं कर्म किं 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 कर्म किम कर्मेति कवयो अप्यत्र मोहिताः। वदतु सन्धयः किम् अकर्मति कर्मेति लक्ष्मी भगिनी वदति खलु वद तत्र किम् सन्धि अकर्मेति किम् अकर्मेति अकर्मेति एतयोः मध्ये सन्धि नास्ति वा किं कर्म इति अकर्म इति एकनिमिषं सा प्रयासं करोति खलु किं कर्म किम् अकर्म इति कः सन्धि भवति देर् A plus E A plus E कर्म इति का सन्धि अस्ति वयं न अधीतवन्तः परन्तु भवन्तः सर्वे जानन्ति खलु आकार अवर्णात् अनन्तरं यदा इक् वर्णः भवति तर्हि सन्धेः नाम किम् सन्धेः नाम गुणसन्धि तर्हि गुणसन्धि वदतु गुणसन्धि किं कर्म किम् अकर्मेति इदानीं कवयोऽप्यत्र एतस्मिन् सन्धि वदतु कवयोऽप्यत्र कवयो अवग्रहचिह्नं पूर्वरूपसन्धि अपि अत्र सन्धि यण् सन्धि उत्तमं सर्वे अवगच्छन्ति वा एतस्मिन् शङ्का नास्ति एक शङ्का अस्ति महोदय वदतु वाणश्री अत्र यत्स्वेन्द्रियाणि यत्सु इन्द्रियाणि आगच्छति यस्तु तदनन्तरं अत्र अवादेशसन्धि आगच्छति अवादेश तदनन्तरं अवादेश नास्ति यणसन्धि अस्ति यदि अवादेश भवति चेत् यस्तव भवति परन्तु अस्तु यस्त्विन्द्रिय I read it as yaha plus tu indriya like Vanishri Bhagini, yes vakara asti chet tatra ukarah पूर्वपदमेव भवितव्यं यकारः अस्ति चेत् इकारः भवितव्यं यस्तु like it is just like I think sir yastu यस्तु परन्तु अत्र यः तु अपि अस्ति यस्तु अपि अस्ति परन्तु अत्र विसर्गसन्धि अपि अस्ति अत्र यणसन्धि अपि अस्ति सकार विसर्ग सकार भवति तदनन्तरं उकारस्य तदनन्तरं सर्वे एक सकाशे न वदतु एकमेकं कृत्वा वदतु किं वक्तुं महोदय यः तु इन्द्रियाणि एव भवति यः तु इन्द्रियाणि मनसा नियम्य आरभते अर्जुन किं कर्म किम् अकर्म इति कवयो अपि अत्र मोहिताः भगवद्गीतायाम् अस्ति अयं श्लोकम् अस्तु It must be kavayah api mahodaya. आम् कवयः अपि अत्र वयम् एकादेशस्य खगावलोकनं कुर्मः how many types of ekadasha are there so first is the gunadesha guna ekadashah then savarna dirgha ekadashah वृद्धि एकादेशः पररूप एकादेशः अस्तु वयं सर्वेषाम् अध्ययनं कुर्मः वयं सर्वे यदा वयं प्रवेशः परिचयः
यदा वयम् अग्रे अग्रे शिक्षास्तरे कोविदस्तरे यदा वयं पठितवन्तः तस्मिन् समये अपि वयम् अधीतवन्तः। इदानीं किञ्चित् ससूत्रं तस्य पठनं कुर्मः। अस्तु, गुणसन्धिः सूत्रम् आद्गुणः। आद्गुणः किं वदति? इदं सूत्रं किं वदति? आत् गुणः। आत् का विभक्ति अस्ति? आत् पंचमी एकवचनं। कस्य वर्णस्य? पंचमी अकारस्य आकारस्य आकारस्य न आकारस्य न। राम इति शब्द स्वीकरोतु, अकारस्य तस्य पंचमी का भवति? रामात् रामात् करेक्ट तर्हि आकारस्य आकारस्य Correct. आकार भवति। Yes. परन्तु अत्र अवर्ण एव स्वीकुर्मः, अकारो वा आकारो वा। अस्तु, गुणः, अत्र गुणः इति आदेशः अस्ति। अत्र अनुवृत्तिः अचि। सो फर्स्ट व्हाट इज द सूत्र सेज? यदा अकारे परे अचि अस्ति चेत् गुण भवति। अकारे परे अचि अस्ति, अच अस्ति चेत् गुण भवति। सो इट डजंट स्पेसिफाई विच अच, all ach. It is an utsarg sutra, it is generalized sutra. अकारे परे अच वर्ण, अकार वर्ण परे यदा कोऽपि अच वर्ण आगच्छति तर्हि गुणः भवति इति वदति। गुणवर्णः अ ए ओ, गुणवर्णः। गुणसन्धिः भवति चेत् ऋकार अपि आगच्छति, अर् अल् आदेशाः भवन्ति। महोदय, प्रश्नः अस्ति, आत् इति तकारस्य तपरस् न भवति, तपरस्त तपरस्य न भवति वा? आत् न, तपरस् अत्र नास्ति, अत्र पंचमी विभक्ति रूपेण एव स्वीकृतमस्ति। अत्र धन्यवादः। पंचमी एकवचनं, गुणः प्रथमा एकवचनम्, आदेशः अस्ति गुणः। अचि इत्युक्ते अचि, संहिताया अचि इत्युक्ते अनुवृत्तिः अस्ति अच इत्यस्य। एकपूर्वपरयोः इति स्थानी अस्ति, पूर्वपरयोः स्थानी अस्ति, पुनः एकः गुणः इति। आद् अचि पूर्वपरयोः एकः गुणः। अ इत्यस्य पंचमी एकवर्ण, अवर्णात्। सो इट इज नॉट अत, इट इज अवर्णात्। अकार अपि अस्ति, आकार अपि अस्ति, आकारात् आकारात् वा इत्यर्थः। अचि परनिमित्तम्, अच वर्णे परे। I don't follow this, Mahodaya. At. आत् इज At पंचमी, पंचमी अवर्णस्य पंचमी। यदा वयं राम इति पदं स्वीकुर्मः, शब्द स्वीकुर्मः, तर्हि पंचमी किं भवति? रामात्। राम आत्, अवर्णस्य आत् इति पंचमी। तर्हि यदा अवर्णात् अनन्तरं यदा कोऽपि अच् भवति तस्य गुणादेशः भवति। अस्तु, इदानीं यदा सः एवं वदति सर्वे अच् भवन्ति वा? एवं नास्ति। यदा अकारे परे यदा अकार अस्ति तर्हि तो सवर्ण दीर्घसन्धिः भवति, स गच्छति, अकार गच्छति। अकारे परे यदा एच् वर्णाः सन्ति, ए ओ ऐ औ, एच् वर्णाः सन्ति, तर्हि वृद्धि भवति, ते अपि गच्छन्ति। ऐ औ अस्ति खलु वृद्धि? हाँ, बट एच् वर्ण, ए ओ ऐ औ, वृद्धि। सो दिस विल हैव अ वृद्धि आदेश, बट एच् वर्ण, अकारे अवर्णात् परे यदा एच् वर्णः भवति तर्हि वृद्धि आदेशः भवति। अकारे परे यदा अवर्ण आगच्छति तर्हि सवर्ण दीर्घ आदेशः भवति। सो व्हाट इज लेफ्ट बिहाइंड इज इ उ रिल ऋ, एक वर्णः। इदानीम् अवर्णात् परे यदा इक् वर्णः भवति तर्हि तयोः गुणादेशः भवति।
First, he generally defines the big circumference of a big sound round of a circle. Then gradually doing the portion, cuts the We are portions. eliminating. Yes, eliminates. So if it is an akara, it will have a savarna dirgha sandhi. It will then an H varna, it will have a vruddhi sandhi. So what is left behind is the ik varna. I, u, ril, ri. So yada akare pare, akare va pare, यदा इक् वर्णः भवन्ति तयोः स्थाने गुणादेशः भवति। इदानीं गुणवर्णः के कः वदति? आ ए ओ। तयोः स्थाने क्रमेण अथवा अकार आगच्छति अथवा एकार आगच्छति अथवा ओकार आगच्छति। अस्तु, परन्तु इकवर्णे रकार अपि अस्ति ऋकार अपि अस्ति। तयोः किं कुर्मः? तर्हि अत्र उरणरपरः इति एकं सूत्रम्। अनेन यदा ऋकारस्य लकारस्य वा गुणादेशः भवति तर्हि आकारेण सह वयं रेफ अथवा लकार क्रमेण कुर्मः। अर् अल्, यतोहि उच्चारणस्थानं समानम् अस्ति। अकार अस्माभिः गुणवर्णः स्वीकृतः, because it cannot have a samanatamam between ekara and okara, because the उच्चारणस्थानं साम्यं नास्ति। परन्तु एकारस्य यदा ऋकारस्य वयम् अकार कुर्मः, परन्तु साम्यं कर्तुं या इच्छा वयम् इच्छामः तर्हि रेफ इत्यस्य आदेशः अर्, तदा लकारस्य तर्हि अल् इति आदेशः उरणरपरः इति सूत्रेण। अस्तु, अकारात् आकारात् वा अनन्तरं संहितायाम् अच् वर्णः विद्यते चेत् पूर्वपरयोः स्थाने गुणसंज्ञकः वर्णः आदेशरूपेण विधीयते। समर्थ अवगच्छति वा? आम् महोदय। अन्तरतमः। तो स्थाने अन्तरतमः इत्युक्ते क्रमेण यस्य यस्य स्थाने भवति। अत्र पश्यन्तु, अवर्णः प्लस अवर्णः, दा उक्तमस्ति आद्गुणः अचि परे। दा अचि वयं क्रमेण वयं तेन सह सवर्णं कुर्मः। अवर्णः यदा अवर्णेन सह आगच्छति तर्हि किं भवति? गुणः भवति वा? न भवति। अनेन अकः सवर्ण दीर्घ इति सूत्रं बाधते। So this is the बाधक सूत्र of आद्गुणः, अकः सवर्णे दीर्घः। अत्र अवर्णेन सह यदा इकारः आगच्छति, इ वर्ण, नॉट इकार, इ वर्णः आगच्छति, तर्हि स्थाने समानत्वं यदा अस्ति चेत् एकार विधीयते। महोदय, अकसवर्णे दीर्घः is 101 and आद्गुणः is 78-7. परन्तु बाध्यः कथं भवति? नहीं, बाधक है ना। बाधक तो बाद में ही आता है। इस वजह से अच्छा, पहले तो सूत्र जनरल बनाता है, बाद में एक एक करके उसको बात करते जाते हैं, टुकड़ा करके ओके, बाद में इतना ही रहता है हमारे पास में। धन्यवाद। इदा पश्यन्तु, सवर्ण दीर्घादेश संधौ राम अधिकम आलयः। अकारे परे आकार अस्ति, अवर्णात् परे पुनः अवर्ण आगच्छति, अने रामालयः इति सवर्ण दीर्घ संधि भवति। रमा अधिकम आश्रयः, अवर्णात् परे पुनः अवर्ण आगच्छति, रमाश्रयः इति दीर्घसन्धि भवति। अत्र अवर्णस्य इ वर्णेन सह यदा सन्धि भवति तर्हि कथं तर्हि समानत्वं कथम् आगच्छति? कोऽपि वदति वा?
समानत्वं कथम् आगच्छति? यदा अकार अस्ति ईकार अस्ति, अनयोः मध्ये साम्यं कथम् आगच्छति? एकारत्वेनैव विधीयते। कण्ठतालु महोदय उच्चारणस्थानं तत्कारणात् अकारः कण्ठकः ईकारः तालु, सो कण्ठतालु इस् एकारः। उत्तमम्। एतयोः कण्ठतालु। एतयोः कण्ठतालु। तर्हि वयम् उदाहरणानि पश्यामः। देव अधिकम् इन्द्र, देवेन्द्र। देव अधिकम् ईश, देवेश। महा अधिकम् ईश, महेश। महा अधिकम् इन्द्र, महेन्द्र। अस्तु। नाउ इदानीम् अवर्णेन सह यदा उवर्णः आगच्छति तर्हि पूर्वपरयोः स्थाने गुणसंज्ञकवर्णः ओकारः विधीयते। कथम्? अवर्णस्य उच्चारणस्थानमस्ति कण्ठः, उवर्णस्य उच्चारणस्थानमस्ति ओष्ठौ। तर्हि ओकारस्य कण्ठोष्ठम्, अनेन ओकारः विधीयते। सूर्य अधिकम् उदय, सूर्योदय। पाद अधिकम् ऊनम्, पादोनम्। गंगा अधिकम् ऊदकम्, गंगोदकम्। एका अधिकम् ऊनम्, एकोनम्। These are very basic sandhis, so I think you must be getting bored. So I am just going a little bit faster. Okay. एतस्मिन् यदा कोऽपि संशयः भवति चेत् पृच्छतु। अवर्णने सह यदा रवर्णः आगच्छति तदा ह्रस्व भवतु वा दीर्घो भवतु, पूर्वपरयोः स्थाने अकारः उरणरपरः इति सूत्रम् आगच्छति। अनेन सह रपरः सन् र परः रेफ परः यस्य सः रपरः आदेशरूपेण अर् इति विधीयते। So there is an the Gunavarna is an akara because ekara and okara doesn't have the samanatvam with the rakara or lakara for that matter. So for both the sthana, a is the common denominator. And just to have a similar sound with the rakara and lakara swaras, they are adding the semiconsonant ref and lakar. एक सन्देहः अस्ति महोदय, उरन् stands for what? उरन् रपरः। उहु अण रपरः, उहु अण रपरः। Who is उच्चारण षष्ठी एकवचन षष्ठी विभक्ति या ऋकार शब्दम्। महोदय उरण् इत्युक्ते किं पुनः एकवारं अत्र यदि वयं ऋकारः वयं पश्यामः अथवा अत्र लकार पश्यामः, तस्य उरणरपर इति सूत्रेण रेफ पर अथा रपर सन् र परे यस्य रेफ परे यस्य सः, अतः रकार वयं पश्यामः खलु, अतः रेफ परे यस्य सः तत्र रपर अथवा लपर, बिकॉज दे हैव द समानत्वम्। रकार लकारो सवर्णम इति वाच्यम्। So lakara and lakara are samana as per the sutram.
उहु So, इति कस्य षष्ठी अस्ति? Rikara. The letter Rikara. ऋकारस्य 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 मातृशब्द स्वीकरोतु मातृशब्द यस्य षष्ठी कः आगच्छति मातुः पितृशब्द पितुः पितुः तर्हि मातुः ऋकारस्य षष्ठी विभक्ति उहु. उः समानरीत्या लपरः अपि भवति परन्तु सूत्रम् एवमेव एकमेव अस्ति so uhu represent rakara but rakara is equivalent to lakar so it represents both अवगच्छति वा आम् आं महोदय अवर्णस्य उच्चारणस्थानं कण्ठः रुवर्णस्य मूर्धा द्वयोरपि स्थाने उच्चारणस्थानेन अन्तरतम्यात् अर् इति एकादेशरूपेण विधीयते देव अधिकं ऋषिः देवर्षिः अत्र अकार अस्ति रकार अस्ति अनयोः स्थाने अर् इति विधीयते देवर्षिः महा अधिकं ऋषिः महर्षिः बालिका अधिकं ऋकारः एवमेव कोऽपि अत्र मीनिंग नास्ति यस्य बालिकर्कारः this is just to give an example बालिकारकारः if it happens after akara and rakara what is happening so it mind that here even though that is an akara when it is becoming a gunadesha it will not be an r it will always be ar even though it is balika but not a balika so when we say r it will be a vruddhi sandhi समान रीत्या उर्ण रपरः सूत्रमत्रापि आगच्छति अवर्ण प्लस रुवर्ण लपरः सन् so here it is not raparah but laparah so akara and lakara al tava adhikam lkarah tavalkarah maha adhikam lkarah mahalkarah अस्तु अवर्ण प्लस ए वर्ण ओ वर्ण ऐ वर्ण ओ वर्ण अत्र आद्गुण न भवति वृद्धिरेचिद्यनेन वृद्धिसन्धि भवति अवर्ण प्लस एच वर्ण वृद्धिसन्धि अवर्ण प्लस इक वर्ण गुणादेश अवर्ण प्लस अवर्ण सवर्ण दीर्घसन्धि अस्तु पश्यन्तु अ वर्ण प्लस इक वर्णे इक प्रत्याहारे इ उ ऋ दीर्घोऽपि ह्रस्वोऽपि एकादेश किं भवति क्रमेण ए ओ अर् अल् Now there is a thing to note that when there is a rakara, it is always gives a chance of a prakriti bhava also. So Brahma plus Rishihi, it will have a two roop, one with Brahmarshihi, and one is a Brahma Rishihi, without the sandhi, prakriti bhava. Tava adhikam rakara, tavalkarha, taval rakaraha. With prakriti bhav and with guna sandhi. Okay. Both the form is valid depending on what is asked. So we will have a Only quick for abhyasa. Rikaram evam. Ha, rukar and lakar. But Raja plus Rishi na that ह्रस्वम होता है ना सर राजा ऋषि ऐसा होता है ना हाँ, पर इसमें भी आएगा. महोदय
in the previous example, Maha plus Rishihi, Maharshihi, Akara we cannot see. So can't we say it is Adrishyam Lopaha? No. Akarshanam आकार न आकारः तथा उकारः अथवा ऋकारयोः स्थाने एकः एव आदेशः भवति खलु अत्र अर् इति आदेशः भवति there is no lopa here both are gone and there is some new word or new varna is coming or varna samudaya not Lopa. no it's not a lopa Astu. इदानीं वदतु एकमेकं कृत्वा वदतु समर्थ भवान् आरम्भं करोतु देव अधिकम् इन्द्रः महोदय देव अधिकम् इन्द्रः अकार अधिकम् इकार भवति एकार भवति देवेन्द्रः भवति उत्तमं लक्ष्मी आर भगिनी महा अधिकम् ईशः आकार अधिकम् इकार ईकार एकार भवति महेश्वरः महेशः महेशः सॉरी महेशः सूर्य अधिकम् उदय सोमशेखर महोदय आं महोदय सूर्य अधिकम् उदयः अकार प्लस उकार ओकारः भवति सूर्योदयः उत्तमं सुचित्रा जय महोदय मम अधिकं ऋणम् अकार ऋकार अर्कारः भवति ममर्णं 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 त्यक्त्वा ऋणम also can we say Yeah, Prakriti Bhava also allowed. प्रकृति भाव अपि भवति बट गुणसन्धि इस् ममर्णं त्यक्त्वा अधिकम् उत्तिष्ठः उत्तिष्ठ एकनिमिषम् सो प्रकृति भावं विकल्पेन अस्ति खलु but for us something it is always prakriti bhava and for some prakriti bhava vikalpena agacchati va So one small doubt. So for Prakriti Bhava, that two words should have meaning, right? Then only it can become Prakriti Bhava. yes here is also two words have a meaning No, Maha that and is what Rishi both have a meaning oh, okay. we will see the prakriti bhava in bit detail later on so all the 2 to 3 sutras are there I will explain everything don't worry so sandhim vibhajata tyaktva uttishthah kenapi na uktam maithili bhagini aham vadami va sujata mahoday sujata gujar mahoday त्यक्त्वा उत्तिष्ठ आदिको ओ भवति त्यक्तोत्तिष्ठ त्यक्तोत्तिष्ठ उत्तमं सन्धिं विभजत महेक्षुः अहं वदामि सर् वदतु महा इक्षुः अगार प्लस इकार महा इक्षुः उत्तमं परमोदारः सुधा भगिनी आं महोदय परम उदारः उत्तमं धन्यवादः ग्रीष्मर्तुः एस लक्ष्मी महोदय ग्रीष्मर्तुः ग्रीष्म प्लस ऋतुः ग्रीष्म प्लस ऋतुः अत्र प्रकृति भावोऽपि भवति गुणापि भवति दिनेश्वर्योदयः दिनेश्वरोदयः दिनेश्वरोदयः वदामि का वदति पद्मावती वदतु दिनेश्वरः वर उदयः पुण्योदकोपेतम् पुण्योदकोपेतम् किसको बोले मैथिली भगिनी भवती एव वदतु पुण्योदकोपेतम्
With this Vibhajita is the most difficult one. Let me. Punyo. Okarah asti tatra. ओकारः कुत्र दृश्यते? Ukara. Ko. Punyodako petam. Punyodako petam. Punyo. Upetam is the second one. So if you are getting the second one, then first one should be very easy. There is nothing left to imagination. I'm a bit. एक निमिष महोदय. पुण्य उदक. Are there any words in this? There are two different sandhis here. So, Punya plus udakam, punyodakam. Punya udaka upetam. Upetam. Punya udaka upetam. Upetam is what is the meaning of upetam? To get. Upeti. Sandhim abhignaya vibhajata. Sureshwaram Dineshwara Nidhishwaram. also. Mahodaya Dineshwara Udayaka. Idanim Sureshwaram Nidhishwaram Gajeshwaram Ganeshwaram. Padmavali Bhagini vadata. Padmavati. Padmavali Bhagini to na drishyate. Katham avayami. Asti va Padmavali Bhagini. वीडियो स्टार्ट कर्तुं न शक्यते मुझे. अस्तु एमे वदतु. अहं वदामि वा? आमां वदतु पद्मावली भगिनी. सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं. सुरः प्लस ईश्वरं सुरेश्वरं. सुरः नास्ति नो. सुर प्लस ईश्वरं. सुर प्लस ईश्वरं निधि प्लस ईश्वरं निधीश्वरं सवर्ण दीर्घ सन्ति. सुरेश्वरं सुर प्लस ईश्वरं सुरेश्वरं इदु गुणसन्ति. गजेश्वरं गज प्लस ईश्वरं गजेश्वरं गुणसन्ति. गणेश्वरं गण प्लस ईश्वरं गणेश्वरं गुणसन्ति. उत्तमम्. अन्यभ्यः अवसरं दद्मः. इदं वाक्यं सुरेश्वरं निधीश्वरं गणेशपञ्चरत्न मध्ये अस्ति महोदय. आम्. भवान् जानाति वा? आम् महोदय, अहं जानामि महोदय. एकवारं तव प्रोग्रामं कुर्मः खलु? कार्यक्रमं कुर्मः. तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणम्. प्राजक्ता महोदय. तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणम्. तथा कृपया आविष्टम सवर्ण दीर्घ संधि. अश्रुपूर्ण आकुले सवर्ण दीर्घ आकुल ईक्षणम गुणसंधि. तथा यहाँ पर कोई अनुस्वार संधि क्यों नहीं बोलता है? हाँ, अनुस्वार संधि है इधर, है ना? आकुल ईक्षणम गुणसंधि. अनुस्वार संधि कृपयाविष्टम अश्रुपूर्ण कुलेक्षणम. अश्रुपूर्ण आकुल ईक्षणम. अश्रुपूर्ण आकुल ईक्षणम. अस्तु. करोति वा? सन्धिं कुरुत. उप अधिकम इन्द्रः. भवानी भगिनी प्रारंभं करोतु. आं महोदय. उप अधिकम इन्द्र उपेन्द्रः. ज्ञानंबाल महोदय. सुलभ अधिकम उपायः.
सुलभोपायः सुलभोपायः उत्तमम्। पद्मावती एस, सप्त अधिकं ऋषयः। सप्तर्षयः। उत्तमम्। सुंदरेश महोदय, परम अधिकम उत्कृष्टम। परमोत्कृष्टम्। उत्तमम्। सोमशेखर महोदय, न अधिकम उन्नतः। नोन्नतः। उत्तमम्। राजा अधिकम ऋषिः। लक्ष्मी आर भगिनी। राजर्षिः। राजर्षिः। उत्तमम्। प्रश्न अधिकम उत्तरम। सुधा भगिनी। आं महोदय प्रश्न प्रश्नोत्तरं प्रश्नोत्तरम्। उत्तमम्। पर अधिकम उपकारः। मैथिली भगिनी, अन्म्यूट् भवतु। परोपकारः। उत्तमम्। रमा अधिकम ईशः। उषा दुबे महोदय। आं महोदय रमेशः। रमेशः। कृष्ण अधिकम वृद्धिः। भवती एव वदतु। कृष्ण कृष्ण अर भवति महोदय। कृष्ण कृष्णर्धिः। उत्तमम्। कृष्णर्थिः। उत्तमम्। सौन्दरी महोदय, हित अधिकम उपवेशः उपदेशः। हितोपदेशः। उत्तमम्। गंगा अधिकम उदकम। गंगोदकम्। उत्तमम्। कः अन्य अहं वदामि। अन्येभ्यः सर्वं दद्मः। अहं सुजाता महोदय वदतु। परम परम अधिक ईश्वरं परमेश्वरं। परमेश्वरः। उत्तमम्। हाँ, ब्रह्म अधिकम ऋषिः। ब्रह्मर्षिः। च अधिकम इति चेति। उत्तमम्। तर्हि इतोपि अस्ति। नास्ति। अस्ति। तवल्कारः। मैथिली भगिनी, तवल्कारः। सन्धिं विभजत। अन्म्यूट् भवतु। अहं वदामि वा? नहीं, मैथिली भगिनी वदति। You always ask me the difficult ones. अल् इति आदेशः कस्य अल् आदेशः भवति? तवल उकारः। नो, तव प्लस लकारः अस्ति चेत् अल् लकारः अस्ति चेत् अल् आदेशः भवति। तवलकारः। तवल्कारः। उत्तमम्। इदानीं सप्तर्षयः। सुजाता भगिनी, सप्तर्षयः। सप्त ऋषयः। ऋषयः कहाँ से आए? सप्तर्षयः। सप्त ऋषयः। महर्षिः। समर्थ। समर्थ। महर्षिः। आं महोदय महर्षिः महर्षिः इति आदेशः अस्ति। महा प्लस ऋषिः महा अधिकं ऋषिः भवति। उत्तमम्। सोमशेखर महोदय, गुणोपेतम्। हाँ महोदय, गुण अधिकम उपेतम गुणोपेतम। उत्तमम्। सौन्दरी प्रभु, कृष्णर्धिः। अन्म्यूट् भवतु। सौन्दरी प्रभु। रिचर्ड महोदय। कृष्णर्धिः। कृष्णऋतिः। कृष्णऋतिः। उत्तमम्। सुलभोपायः। सुलभोपायः। सुरेखा महोदय, सुरेखा दारेकर महोदय। सुलभ उपायः। सुरेखा महोदय। सुलभोपायः। न श्रूयते भगिनि। अस्तु, त्यजतु। अन्य कोऽपि वदतु कृपया। सुन्दरेश महोदय।
सुलभ उपायः। उत्तमम्। अहं वदामि वा चेति? सरलं वदति चेति वदतु। च इति। च इति। अस्तु। पुरुषोत्तमः। सुचित्रा जय महोदय। पुरुषोत्तमः। पुरुष प्लस उत्तमः पुरुषोत्तमः। उत्तमं। धीरोद्धतः। धीरोद्धतः। रोहिणी भगिनी। धीरोद्धतः। रोहिणी भगिनी श्रूयते वा? is there, Mahodaya. किमस्ति? After Seti. किम्? नोन्नतः ओमिट किया आप। छोड़ दिया। नोन्नतः बोलिए। नोन्नतः बोलिए चलिए। वदतु। अहं वदामि वा? सरलं नास्ति। लक्ष्मी आर भगिनी वदतु। नोन्नतः। न उन्नतः। उत्तमं। परोपकारः। प्राजक्ता महोदय। परोपकारः। परोपकारः। उत्तमं। सोमशेखर महोदय। जिह्वेति। जिह्वा इति। जिह्वे। देवर्षिः। ज्ञानंबाल महोदय। देवर्षिः। देव ऋषिः। उत्तमम्। आह्वयामि। पद्मावली भगिनी। प्राचीन प्लस उक्तिः। प्राचीनोक्तिः। न, पुनः ध्यानेन पश्यतु। उक्तिः हो प्राचीना प्लस उक्तिः प्राचीनोक्तिः। प्राचीना अधिकम उक्तिः प्राचीनोक्तिः। प्राचीना। प्राचीना प्राचीना न प्लस इच्छति यच्छति। अहं वदामि वा? हाँ वदतु। अहं वदामि वा? श्रोतुं शक्यते? न इच्छति। नेच्छति। अस्तु। दारेकर महोदय भवती वदतु। महोद्देशः। अन्म्यूट् भवतु। महोद्देशः। हाँ महत् उद्देशः। न। महा उद्देशः। महा उद्देशः। उत्तमं। महा उद्देशः। अस्तु तर्हि वयं समापयामः। अग्रिमे बुधवासरे सवर्णदीर्घसन्धिं पश्यामः। अस्तु। एतस्मिन् कापि शङ्का अस्ति, सन्देहः अस्ति वा? किमपि सरलम् अस्ति, अस्मिन् कापि शङ्का न भवेत्। वृद्धिसन्धेः बहवः किं वदामि, किञ्चित् आदेशाः सन्ति। भिन्नाः आदेशाः सन्ति। सवर्णदीर्घ भिन्न आदेशाः न सन्ति, परन्तु वृद्धिसन्धेः आदेशाः सन्ति। वयं पश्यामः। अस्तु तर्हि समापयामः वर्गस्य। अस्तु महोदय। अस्तु महोदय।